अर्जुन उवाच भगवन् सर्वभूतात्मन् सर्वभूतेषु वै परमात्मस्वरूपेण स्थितं वेद्मि तदव्ययम् क्षेत्रेषु येषु येषु त्वं चिन्तनीयो मया द्युता चेतसः प्रणिधानार्थं तन्माख्यातुमर्हसि यत्र यत्र चयन्नाम प्रीतये भवत स्तुतौ प्रसादसुमुखो नाधा, तन्ममाशेषतो वद श्रीभगवानुवाच सर्वगः सर्वभूतोऽहं न हि किञ्चिद् विना चराचरे जगत्यस्मिन् विद्यते कुरु सत्तमा तथापि येषु स्थानेषु चिन्तनीयोऽहमद्युना स्तोतव्यो नामभिव्यैस्तु श्रूयतां तद्वदामि ते पुष्करे पुण्डरीकाक्षं गयाञ्च गदाधरं लोहदण्डे तथा विष्णुम् स्तरति दुष्कृतं राघवं चित्रकूटे तु प्रभासे दैत्यसूदनं वृन्दावने च गोविन्दं मास्तु वन् पुण्यभाग्भवेत् जयं जयन्त्या तद्वच्च जयतं हस्तिनापुरे पुरे वराहं कर्तमालेतु काश्मीरे चक्रपाणिनम् जनार्दनं च कुब्जाम्रे च केशवं कुब्जके श्रीधरम् तत्पद्गङ्गाद्वारो सुरोत्तमम् सालग्रामे हरिं गोवर्धनाचले पिण्डारके च दुर्बाहुं शङ्खोद्धारे च शङ्खिनम् कुरुक्षेत्रे यमुनायां त्रिविक्रमं विश्वेश्वरं तथा शोणे कपिलं पूर्वसागरे श्वेतद्वीपपतिं चापि गङ्गासागरसङ्गमे भूधरं देविका नद्यां प्रयागे चैव माधवम् नरनारायणाख्यां च तदा बदरिकाश्रयमे समुद्रे दक्षिणे स्तव्यं पद्मनाभेति पाल्गुना द्वारकायां तथा कृष्णं स्तुवं स्तरति दुर्गतिम् रामनादम् महेन्द्राद्रौ कृषिकेशं तथार्भुदे अश्वतिदेहयग्रीवं विश्वरूपं हिमाचले नृसिंहो कृतसौचेतु पिपाशायं विजप्रियम् नैमिषे यज्ञपुरुषं जिम्बूमार्गे तथा अनन्तं सैन्धवारण्ये दण्डके उत्पलावर्तके सौरिं नर्मदायां श्रियपतिं दामोदरं दैवतके नन्दायां जलशायिनम् सर्वयोगेश्वरं चैव सिन्धुसागरसङ्गमे सह्याद्रौ देवदेवेशं वैकुण्ठम् माधवेवने सर्वपापहरं विन्ध्ये चोड्रेषु पुरुषोत्तमं हृदये चापि कौन्तेय परमात्मानमात्मनः वटे वटे वैश्रवणम् चत्वरे चत्वरे शिवम् पर्वते पर्वते रामं सर्वत्र मधुसूदनम् नरं भूमौ तथा नोम्मि कौन्तेयगरुडद्वयं च सर्वत्र संस्मरे ज्योतिषाम्पतिम् अत्ययन् प्रणमन्स्तुन्वन् संस्मरंश्च धनञ्जया एतेष्वेतानि नामानि नरपात्रमुच्यते स्थाने श्वेतेषु मन्नाम्ना मेतेषां प्रणये नरः द्विजानां प्रीणनं कृत्वा स्वर्गलोके महीयते नामान्येतानि कौन्तेय स्थानान्येतानि चात्मवान् जपन्वै पञ्चपञ्चाशासन्ध्यं मत्परायणः त्रीणि जन्मानि यत्पापं चावस्तात्ते कृतं त्रीणि जन्मानि यत्पापं चावस्तात्रितये कृतं तक्षालयत्य सन्दिग्धं जायते च शताङ्कुले द्विकालं वाजपेन्नेव वा दिवारात्रौ च तस्माद् विमुच्यते पापात् सद्भावपरमो नरः जप्तान्येतानि कौन्तेय सकृत्याद्धासमन्वितं मोचयन्ति नरं पापाद्य त्रैत्रैव त्रै दिने कृतम् मोचयन्ति नरं पापाद्य तत्रैव दिने कृतं धन्यं यशस्यम् आयुष्यं येयं कुरुकुलो द्वः ग्रहानुकूलतां चैव करोद्यासु न संशयः उपोषितो मत्परमः स्थानेष्वेतेषु मानवः कृतायतनवासश्च प्राप्नोत्यमभिमतं फलम् उत्क्रान्तिरप्यशेषु स्थानेष्वेतेषु सस्यसे अन्यस्थानाक्षतगुणे वेतश्वनसि नादिकं यस्तु मत्परमःकालं करोत्येतेषु मानवः देवानामापि पूज्योऽसौ मम लोके महीयते स्थानेष्वदैतेषु च एव वसन्ति सम्पूजयन्ते मम सर्वकालम् तदेह चान्ते ते प्रयान्ति नाकञ्च लोकं समाप्नुवन्ति अर्जुनमुवाच भगवन् सर्वभूतात्मन् सर्वभूतेषु भवान् परमात्मस्वरूपेण स्थितं वेद्मि तदव्ययम् क्षेत्रेषु येषु येषु त्वं चिन्तनीयो मया च्युता चेतसः प्रणिधानार्थं यत्र यत्र च यन्नाम प्रीतये भवत प्रसादसुमुखो नाथ तन्ममाशेषतो वद श्रीभगवानुवाच सर्वकः सर्वभूतोऽहं न हि किञ्चिद् विना चराचरे जगत्यस्मिन् विद्यते कुरु सत्तमा तथापि येषु स्थानेषु चिन्तनीयोऽहमद्युना स्तोतव्यो नामभिन्यैस्तु श्रूयतां तद्वदामि ते पुष्करे पुण्डरीकाक्षं गयाञ्च गदाधरं लोहदण्डे तथा विष्णुम् स्तुवंस्तरति दुष्कृतं राघवं चित्रकूटे तु प्रभासे दैत्यसूदनं वृन्दावने च गोविन्दम् मास्तु वन् पुण्यभाग् जयं जयन्त्या तद्वच्च जयतं हस्तिनापुरे पुरे वराहं कर्दमालेतु काश्मीरे चक्रपाणिनम् जनार्दनं च कुब्जाम्रे च केशवं कुब्जके श्रीधरं तत्तत् गङ्गाद्वारो सुरोत्तमम् सालग्रामे हरिं गोवर्धनाचले पिण्डारके च दुर्बाहुं शङ्खोद्धारे च शङ्खिनम् वामनञ्च कुरुक्षेत्रे यमुनायाम् त्रिविक्रमं विश्वेश्वरं तथा शोणे कपिलं पूर्वसागरे श्वेतद्वीपपतिं चापि गङ्गासागरसङ्गमे भूधरम् देविका नद्यां प्रयागे चैव माधवम् नरनारायणाख्यां च तथा बदरिकाश्रयमे समुद्रे दक्षिणे स्तव्यं पद्मनाभेति पाल्गुना द्वारकायां तथा कृष्णं स्तुवं स्तरति दुर्गतिम् महेन्द्राद्रौ कृषिकेशं तथार्बुदे अश्वतिर्देहयग्रीवं विश्वरूपं हिमाचले नृसिंहौ कृतसौ चेतु पिपाशायं विजप्रियम् नैमिषे यज्ञपुरुषं जम्बूमार्गे तथा अनन्तं सैन्धवारण्ये दण्डके उत्पलावर्तके सौरिं नर्मदायां श्रियपतिं दामोदरं दैवतके नन्दायां जलसायिनम् चैव सिन्धुसागरसङ्गमे सह्याद्रौ देवदेवेशं वैकुण्ठं माधवेवने सर्वपापहरं विन्ध्ये चोड्रेषु पुरुषोत्तमं हृदये चापि कौन्तेय परमात्मानमात्मनः वटे वटे वैश्रवणं चत्वरे चत्वरे शिवम् पर्वते पर्वते रामं सर्वत्र मधुसूदनम् नरं भूमौ तथा नोम्मि कौन्तेयगरुडद्वयं वासुदेवं च सर्वत्र संस्मरे ज्योतिषाम्पतिम् अत्ययन् प्रणमन्स्तुन्वन् संस्मरंश्च धनञ्जया एते श्वेतानि नामानि नरपात्रमुच्यते स्थाने श्वेतेषु मन्नाम्ना मेतेषां प्रणये नरः द्विजानां प्रीणनं कृत्वा स्वर्गलोके महीयते नामान्येतानि कौन्तेय स्थानान्येतानि चात्मवान् जपन्म पञ्च पञ्चाशासन्ध्यं मत्परायणः त्रीणि जन्मानि यत्पापं चावस्तात्रियते कृतम् त्रीणि जन्मानि यत्पापं चावस्तात्रितये कृतं तक्षालयत्य सन्दिग्धं जायते च शताङ्कुले विकालं वाजपेन्नेव वा, दिवारात्रौ च यत्कृतं तस्माद् विमुच्यते पापात् तद्भावपरमो नरः जप्तान्येतानि कौन्तेय सकृच्च दासमन्वितं मोचयन्ति नरं पापाद्य दिने कृतम् मोचयन्ति नरं पापाद्य तत्रैव दिने कृतं धन्यं यशस्य आयुष्यं येयं कुरुकुलो द्वः ग्रहानुकूलतां चैव करोद्यासु न संशयः उपोषितो मत्परमः स्थाने मानवः कृतायतनवासश्च प्राप्नोत्यमभिमतं फलम् उत्क्रान्तिरप्यशेषु स्थानेष्वेतेषु सस्यसे अन्यस्थानाक्षतगुणे मेतश्वनसि नादिकं यस्तु मत्परमःकालं करोत्येतेषु मानवः देवानामापि पूज्योऽसौ मम लोके महीयते स्थानेष्वदैतेषु च एव सन्ति सम्पूजयन्ते मम सर्वकालम् तदेह चान्ते त्रिधवं प्रयान्ति नाकञ्चलोकं समाप्नुवन्ति इति श्रीविष्णुधर्मोत्तरे तृतीयखण्डे मार्कण्डेयभद्रसंवादे अर्जुनं प्रति कृष्णोपदेशे स्थानविशेषकीर्तनमहात्म्यवर्णनो नाम पञ्चविंशत्युत्तरशततमो ध्यायः सम्पूर्णम्